एकक्षणम्। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लभी वल्लभायार्चितायात्मने कंसवद्विध्वंसिने वंशिने ते नमः। नमो नलिननेत्राय वेणुवाद्यविनोदिने राधाधरसुधापान शालिने वनमालिने वेदानुद्धरते जगन्निवहते भूगोलमुद्बिभ्रते दैत्यं दारयते बलिं छलयते क्षत्रक्षयं कुर्वते पौलत्स्यं जयते हलं कलयते कारुण्यमातन्वते म्लेच्छान्मूर्छयते दशाकृतिकृते कृष्णाय तुभ्यं नमः। सुंदरम। अंतिमम। कालाद्यनवच्छिन्नान नहीं बोला, ये नहीं रहता है। हाँ, प्रथम द्वितीयम अस्ति तथैव। नमो नलिन नेत्राय दिक्कालाद्यनवच्छिन्ना दिक्कालाद्यनवच्छिन्ना अनन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। सुंदर। बहुत अनंत चिन्ह मात्र न उच्चारण में दिक्कालाद्यनवच्छिन्ना नंत चिन्ह मात्र मूर्तये। दिक्कालाद्यनवच्छिन्नान् नंत चिन्ह मात्र मूर्तये। प्रैक्टिस करते हैं सर। समीचीनम्। अन्यः कः श्रावयति सुभाषितानि? अहं प्रयत्नं करोमि। आम्, वदतु। स्वागतम्। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लभी वल्लभायार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। नमो नलिननेत्राय विष्णुवाद्य विनोदिने राधाधरसुधापान शालिने वनमालिने वेदानुद्धरते जगन्निवहते भूगोलमुद्बिभ्रते दैत्यं दारयते बलिं छलयते क्षत्रक्षयं कुर्वते पौलत्स्यं जयते हलं कलयते कारुण्यमातन्वते म्लेच्छान् मूर्छयते दशाकृतिकृते कृष्णाय तुभ्यं नमः। दिक्कालाद्यनवच्छिन्ना नन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। अस्तु। समीचीनं। सुन्दरं। बहु उत्तमम्। अन्यः कः वदति? एकः कोऽपि अन्यः? एतानि चत्वारि सुभाषितानि कः वदति? एकः कोऽपि? प्राप्तिः भवती वदति वा? आं प्रयत्नं करोमि अहम्। अवश्यं। स्वागतम्। विष्णवे जिष्णवे शङ्किने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लभी
वल्लभायार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः। नमो नलिनने नमो नलिननेत्राय वेणुवाद्य विनोदिने राधाधरसुधापान शालिने वनमालिने वेद वेदानुद्धरते जगन्निवहते भू सॉरी कैसा बोलना है रेखा महोदय एकदा दर्शयतु। रेखा महोदय। वेदानुद्धरते जगन्निवहते भूगोलमुद्विप्रते। हाँ रामो राजमणि स्मरति। हाँ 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 समान। वेदानुद्धरते जगन्निवहते भूगोलमुद्बिभ्रते दैत्यं दारयते बलिं छलयते क्षत्रक्षयं कूर्वते पौलस्त्यं जयते हलङ्कलयते कारुण्यमातन्त्वते म्लेच्छान् मूर्छयते दशाकृतिकृते कृष्णाय तुभ्यं नमः। दिक्कालाद्य नवच्छिनान् वच्छिन्ना दिक्कालाद् दिक्कात्यनवच्छिन्ना दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। फिर एक बार बोलती हूँ मैं। दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। समीचीनं, बहु सुन्दरं, स्पष्टं सर्वेषां। वेदानुद्धरते एतस्य सुभाषितस्य अर्थं कः वदति? वेदानुद्धरते इति सुभाषितस्य अत्र सुभाषिते अधिकांशरूपेण कस्याः कस्याः विभक्त्याः प्रयोगः अस्ति? सर्वाधिकं का विभक्तिः अस्ति? द्वितीय क्रमाङ्के का विभक्तिः अस्ति? वेदान् द्वितीय बहुवचनं। वेदान् उद्धरते नमः। यः वेदान् उद्धरते कृष्णः नमः। सः कृष्णः कृष्णाय नमः। उद्धरते इति प्रथम पुरुषस्य एकवचनम् अस्ति वा किमस्ति? प्रथमपुरुष एकवचनम्। उद्धरते उद्धारं करोति। आत्मनेपदमस्ति खलु? सत्यम्? आत्मनेपदम् उद्धारते। सम्यक् अस्ति उत्तरम्? अनुरुद्धन् वेदान् उद्धरते। अहं भवतः सर्वान् भवतीः सर्वाः च न महोदय, चतुर्थी अस्ति। एक वचन आएगा। चतुर्थी एक वचन आएगा। चतुर्थी एक वचन है। हाँ सर, मुझे लगता है चतुर्थी एक वचन। वेदों का उद्धार करने वाले कृष्ण को नमः। अच्छा, वेदों तो के विभक्तौ किं रूपं भवति? नमस्कारार्थ चतुर्थी। वेदान् उद्धरते। उद्धरन् उद्धरन्तौ उद्धरन्तः उद्धरन्तम् अच्छा, ऐसा है क्या? व्याम आएगा ना द्वितीय में। शत्रु प्रत्यय उद्धरते। विभक्ति में बोला ना, उद्धरन् उद्धरन्तौ उद्धरन्तः उद्धरते उद्धरत्याम् उद्धरति। कैसे बनेगा? ये तो फर्स्ट उद्धरते
उद्धरभ्याम् उद्धरभिः शत्रु प्रत्यय है इसलिए उद्धर क्रियापदमस्ति उद्धरति। किं क्रियापदमस्ति? उद्धरति उद्धरति अत्र उत् उपसर्ग अस्ति, ह्रू इति क्रियापदमस्ति। उत् हरति मिलकर के बनता है, द और ह मिलकर ध बन जाता है। उद्धरति उद्धारम करोति। उद्धरति एतस्य शत्रु प्रत्ययान्ते रूपम भवति। ई हटा दीजिए, वर्तमान काल का ई हटा दीजिए, क्या बन जाएगा? उत्तरन्तौ उत्तरतः उद्धरत। प्रातिपदिकम् अस्ति उद्धरत। धरत् प्रथमा विभक्त रूपम किं भवति? उद्धरन् उद्धरन् उद्धरन्तः उद्धरन्तौ उद्धरन्तः उद्धरन्तौ उद्धरन्तः प्रथमा। उद्धरति द्वितीया विभक्तौ किं भवति? उद्धरम् उद्धरन्तम् उद्धरम् उद्धरन्तम् उद्धरन्तौ उद्धरतः उद्धरन्तौ उद्धरतः उद्धरन्तम् उद्धरतौ उद्धरन्तौ उद्धरतः। अस्तु, तृतीया विभक्तौ किं रूपं भवति? उद्धरते उद्धरते। तृतीया विभक्ति उद्धरोभ्याम् उत्तरोभ्याम् उद्धरोभ्यः उद्धरोभ्याम् उद्धरभ्याम् उत्तरभ्याम् उत्तरभिः उद्धरोभ्याम होगा ना मोए। कैसे होगा उद्धरोभ्याम? नियम क्या है? यदि शब्द तकारांत है, उद्धरत तकारांत है या क्या किमंत शब्द? तकारांत। तो तकारांत को भ्याम और भीही में क्या हो जाता है? उद्धरद्भ्याम दो आएगा उद्धरद्भ्याम। उद्धरद्भ्याम और उद्धरद भीही। उद्धरद्भिः उद्धरते अब चतुर्थी में क्या बनेगा? उद्धरते ते उद्धरद्भ्याम् उद्धरद्भ्यः चतुर्थी किं भवति? उद्धरते उद्धरद्भ्याम् उद्धरद्भ्यः। उद्धरते उद्धरद भ्याम और उद्धरद यह। हाँ, तो उद्धरते चतुर्थी एकवचनम्। उद्धरते किमस्ति? चतुर्थी विभक्ति चतुर्थी एक वचनम। उद्धरते आत्मनेपदे अपि उद्धरते भवति, किंतु अत्र आत्मनेपदम नास्ति। मैं आपको उलझाने के लिए बोल रहा हूँ और आप हाँ में हाँ करें। हाँ जी सर, हाँ जी सर। आत्मनेपदम अस्ति वा उद्धरते? न आत्मनेपदम नास्ति। चतुर्थी एक वचनम अस्ति। अपने उत्तर पर सही है उत्तर, तो उसके पर कायम रहना है, टिके रहना है। मैं उलझाने के लिए कुछ भी लट्टू डालूं, आपको घूमना नहीं है। आपको पता होना चाहिए क्या है और क्या नहीं। उद्धरते, तो
वेदान उद्धरन, वेदान उद्धरन्तौ, वेदान उद्धरन्तः, वेदान उद्धरन्तम। इसके वाक्य बना सकते हैं प्रथमा से चतुर्थी तक। वेदान उद्धरन श्री कृष्ण अस्ति, अहम वेदान उद्धरन्तम श्री कृष्णं पश्यामि, वेदान उद्धरता श्री कृष्णेन सह संवादं करोमि। भवति वाक्यमेवं शक्यते। आं महोदय। वेदान उद्धरता श्री कृष्णेन सह अहम संवादं करोमि, वेदान उद्धरते श्री कृष्णाय नमः करोमि, वेदान उद्धरतः षष्ठी विभक्ति पंचमी विभक्ति, वेदान उद्धरतः श्री कृष्णात् अहम आशीर्वादं स्वीकरोमि, वेदान उद्धरतः श्री कृष्णस्य गुणान् अहम धारयामि, वेदान उद्धरति श्री कृष्णे मम श्रद्धा अस्ति, मम भक्ति ही अस्ति। बनेगा वाक्य ऐसा। आम न आं महोदय। हाँ। अरे उद्धरते निवहते इति किमस्ति। जगत को बहने वाला, जगन निवहते, वहन करने वाले, जगत को वहने वाले। निवहते। यदि नमः प्रयोग करेंगे तो चतुर्थी विभक्ति, नमः प्रयोग करेंगे तो चतुर्थी विभक्ति, और नमामि प्रयोग करेंगे तो कौन सी विभक्ति आएगी। तृतीया। हाँ, तो ऐसा वाक्य बन सकता है क्या। देखिए, वेदम नमामि, वेदान वेदान उद्धरन्तं श्रीकृष्णं नमामि, वेदान उद्धरन्तं श्री कृष्ण कृष्णाय नमः। अहम श्रीकृष्णं नमामि, अहम श्री कृष्णं नमामि, अहम वेदान उद्धरतं श्रीकृष्णं नमामि, अहम वेदान उद्धरन्तं श्री कृष्णं नमामि, और वेदान उद्धरते श्री कृष्णाय नमः। ठीक है। नमः प्रयोग करेंगे तो चतुर्थी विभक्ति, और नमामि प्रयोग करेंगे तो द्वितीया। वेदान उद्धरते, बताइए क्या पंचमी उद्धरतः के साथ वाक्य श्री कृष्ण के ऊपर। हाँ, वेदान उद्धरतः श्री कृष्णात् अहम आशीर्वादं स्वीकरोमि, आशीर्वादं स्वीकरोमि। आशीः आशिषी आशिंषि अथवा आशीः आशिषौ आशिष स्त्रीलिंग। अहम आशिषं स्वीकरोमि, आशिषः स्वीकरोमि। धन्यवाद। तो दारयते आत्मनेपदे प्रथम पुरुष एकवचनं खलु दारयते। न महोदय, चतुर्थी। दारयते आत्मनेपदे, हाँ, चतुर्थी एकवचनमस्ति, आत्मनेपदं नास्ति। अस्तु। दिक्कालाद्यनवच्छिन्ना एतस्य सुभाषितस्य अर्थं कः वदति। दिक्कालाद्यनवच्छिन्ना नन्तचिन्मात्रमूर्तये एतस्य सुभाषितस्य अर्थं कः वदति। नास्ति कोऽपि, कोऽपि कापि नास्ति। कोऽपि प्रयत्नं न करोति। विच्छेदनं प्रयत्नं करोमि महोदय। हाँ, करोतु करोतु बाला महोदय। दिक्कालादि अधिकम् अनविच्छन्नः
अधिकम् अनन्तः अनंत चित्त मा दिक् अधिकं कालादि अधिकम् अनविच्छनः अधिकम् अनंत दिक् काल आदि। दिक् काल आदि। अवच्छिन्न कहते कटा हुआ, अवच्छिन्न। उचितम एतस्य विपरीतम अनुचितम। आस्तिकः न आस्तिक इति मास्तु, उचितम अनुचितम। आर्यः अनार्यः। इष्टम अनिष्टम अनिष्टम। अवच्छिन्नम विपरीतम अनवच्छिन्नम अनवच्छिन्नम। दिक् कालादि अनवच्छिन्न। अवच्छिन्न कहते कटा हुआ, दिशा की दृष्टि से जो कटा हुआ है, काल की दृष्टि से जिसके टुकड़े हो सकते हैं, वो दिक् कालादि अवच्छिन्न। किंतु भगवान कैसा है, ईश्वर कैसे हैं? दिक् कालादि से अवच्छिन्न है या अनवच्छिन्न? अनवच्छिन्न हाँ, दिशा की दृष्टि से उनके टुकड़े नहीं हो सकते। उत्तर में है तो पश्चिम में नहीं, पश्चिम है तो पूरब नहीं, पूरब है तो उत्तर नहीं, ऐसा नहीं है दक्षिण में। तो किसी भी दिशा से कटे हुए नहीं है, मतलब सभी दिशाओं में व्याप्त है, वो सर्वव्यापक है, सभी कण कण में है। और काल की दृष्टि से भी अवच्छिन्न नहीं। हम तो काल की दृष्टि से अवच्छिन्न होते हैं। किसी व्यक्ति का जन्म हुआ, उससे पहले के समय में वो नहीं था, लेकिन ईश्वर के लिए ऐसा नहीं है, वो अनादि काल से है और अनंत काल तक रहेंगे। तो दिक् कालादि से वो अनवच्छिन्न है। और कैसे है वो? अनंत चिन्मात्र मूर्ति। अनंत है। और कैसे है? चिन्मात्र मूर्ति। चित मात्र चित मात्र। चित मात्र है। चित मतलब चेतन मात्र, जड़ता नहीं है। त को फिर न हो जाता, तो आधा अक्षर, इसलिए चित मात्र को चिन्ह मात्र बोला जाता है। चिन्ह मात्र मूर्ति ही, उसकी मूर्ति क्या है? वो चेतनता ही उसकी मूर्ति है, बाकी कोई मूर्ति नहीं है। संसार में जहां जहां चेतनता दिख रही है वही उसकी मूर्ति है। चिन्ह मात्र मूर्तये। मूर्तये कौन सी विभक्ति है? चतुर्थी चतुर्थी। तो यहाँ पर देखिए कितना बड़ा शब्द है, ये पूरा एक शब्द है। दिक् कालाद्यनवच्छिन्ना नंत चिन्मात्र मूर्तये। मूर्ति, ये पूरा एक शब्द है। इतने सारे शब्द मिलकर के एक शब्द बना है। दिक् शब्द एक है, काल दूसरा है, आदि तीसरा है, अनवच्छिन्न दो शब्द मिलके बना है, अनंत अलग है, चिन्ह अलग है, मात्र अलग है, लेकिन सभी मिलकर के मूर्ति शब्द के साथ एक शब्द बन गया, मूर्ति। दिक् कालाद्यनवच्छिन्नानंत चिन्ह मात्र मूर्ति। ये पूरा इकारांत स्त्रीलिंग शब्द बना और उसकी चतुर्थी है मूर्तये। नंत चिन्ह मात्र मूर्तये। उद्धरति, धरति में हरू धातु है, हरति। तो नंत चिन्ह मात्र मूर्तये। और दूसरा क्या लक्षण बताया? स्व अनुभूति एकमानाय। उसका माप या परिमाण क्या है? स्व अनुभूति। स्वानुभूत्येकमान। और जब इस शब्द की चतुर्थी क्या बनेगी? मानाय।
हाँ, तो इतना बड़ा एक शब्द है, कितने भी शब्द मिले हो समास होने के बाद ऐसा होता है। स्वानुभूत्येक मान, स्वानुभूत्येक मानाय। और क्या गुण है? शांत, अनुभूति। शांत, ये 2 अक्षर का शब्द है। शांत चतुर्थी तेज, विभक्ति शांताय। इतोपि कः शब्द अस्ति? तेज, तेज। तेजस, तेजस। तेजस शब्द से चतुर्थी का भवति? तेजसे। तेजसे, तेजसे तेज से। नपुंसकलिंग। हाँ, तेजस तेजसे। शांताय तेजसे नमः। अस्तु, अधुना वयं कथां प्रति अग्रेसरामः। कथां पठामः। अधुना पर्यन्तं कथायां किं किं पठितवन्तः? कोऽपि वक्तुं शक्नोति वा? संक्षेपेण सारं 5-7 वाक्येषु सारं कोऽपि वदति वा कथाया? अवनी महोदय। महोदय इतना तो नहीं। प्रारम्भं करोतु, चिन्ता नास्ति, अग्रे अन्यः कोऽपि वदति। एकदा लघुपतनकः वायसः हिरण्यकं मूषिक, नहीं लेकिन आपने 5 वाक्य में बोला ना, तो वो तो चलेगा चलेगा, प्रारम्भं करोतु। वदतु भवती, किम् अभवत्? मुझे ऐसे तो आज आप बोलिए, आप एक वाक्य बोलिए, बाकी आगे दूसरा देखते हैं कौन क्या करता। प्रारम्भं करोतु भवती। एक दिन लघुपतनक संस्कृतेन। एकदा लघुपतनक वायसः अवदत्, मित्र एषः प्रदेशः मह्यं न रोचते। एषा कथा न, एषा चतुर्थी विभक्त्या, तृतीया विभक्ति पर्यन्तं वयं किं पठितवन्तः? अब तक हमने क्या पढ़ा है वो पूछो, ये तो अभी पढ़ना बाकी है। हाँ वो तो वो नहीं पता है। अद्य वयम् अग्रे पठामः खलु, तर्हि पूर्वं किं किं पठितवन्तः? रेखा महोदय। आं सर्, प्रयत्न करोमि। आं करोतु। महिमारूपे नाम एका नगरी आसीत्। अमरशक्तिः नाम राजा अस्ति। बहुशक्ति, उग्रशक्ति, अनन्तशक्ति, त्रय पुत्रा आसीत्। विष्णु शर्मा नाम एक ब्राह्मण अस्ति। लब्धकीर्ति आसीत्। सम्यक्। पुत्राः राजास्य पुत्राः मूर्खाः आसीत्। समीचीनम्। शास्त्रनिपुणां शास्त्र निपुणा करने के लिए क्या करेंगे? विष्णु शर्मा नाम लब्धे ब्राह्मण। हाँ, राजा अवदत्, अहं ग्रामशतं दास्यामि। विष्णु शर्मा वदति, विद्या विक्रयम् अहं न करोमि। तत्पश्चात् स वदति, अहं 6 मासात् किं करोमि? 6 मासेषु अहं प्रयत्नं करोमि शास्त्रनिपुणां भवति।
पंचतत्राणि स नीतिशास्त्र मित्र प्राप्ति मित्र भेद काकोलिक्यम लब्ध प्राणाश नामना नीतिशास्त्र पुस्तक रचयित सुन्दरं। कथायाः आमुखं भवती उक्तवती, प्रयत्नं कृतवती। वयं पठामः तर्हि तस्य स्मरणम् आवश्यकं। यं यं विषयं वयं पठामः पुनः यदि स्मरामः तर्हि आत्मविश्वासपूर्वं वक्तुं शक्नुमः। भयं मास्तु, चिन्ता मास्तु, अहं वदामि तर्हि दोषः भवति तर्हि किं भविष्यति, कथं वदामि, एतत् चिन्तनं मास्तु। केवलं काञ्चीनगरी तः कथा आसीत्। सुन्दरं। तस्य एकः नग्रोधतरु आसीत्। नग्रोधतरु उपरि लघुपतनक नाम एक वायसः अधितिष्ठति। समीचीनम्। एकदा लघुपतनक एकव्याधम् अपश्यत्। व्याधं दुरात्मा पापात्मा आसीत्। व्याधं पापात्मा आसीत् वा व्याधः पापात्मा आसीत्? व्याधः समीचीनम्। अन्यः पूर्तिं करोति कथम्? उत्तमः प्रयत्नः, अभिनन्दनम्। अश्विनी महोदय, शिल्पा महोदय, पुष्पा महोदय। नास्ति कोऽपि? क्या हो गया आप लोगों को? कुतः वदामि महोदय? प्रारम्भतः वदतु। काञ्ची नाम नगरी। एका काञ्ची नाम नगरी आसीत्। तत्र एकं नग्रोधतरुम् उपरि लघुपतनकः नाम वायसः निवसति स्म। समीचीनम्। एकदा एकं दुरात्मानं व्याधं तत्र आगच्छत्। एकदा पश्यन्तु, विभक्तीनाम् उपयोगः अत्र भवति। लघुपतनकः एकं दुरात्मानं व्याधम् अपश्यत्। अत्र का विभक्ति अस्ति? व्याधम् इति का विभक्ति अस्ति? द्वितीया। दुरात्मानं व्याधम् अपश्यत्। दुरात्मानं का विभक्ति अस्ति? द्वितीया। लघुपतनकः दुरात्मानं व्याधम् अपश्यत्। पश्यति अर्थः अस्ति, अतः द्वितीया विभक्ति। किन्तु तत्र आगच्छति इति वदामः तर्हि का विभक्ति आवश्यकी? प्रथमा। तर्हि किं भवति वाक्यं प्रथमा विभक्त्यां? तत्र एकः दुरात्मानः व्याधः अगच्छत्। आत्मा शब्दस्य रूपाणि कथं भवति? दुरात्मानः आत्मा शब्दस्य, आत्मन शब्दस्य रूपाणि। आत्मा, आत्मानौ, आत्मानः। आत्मानः बहुवचने अथवा एकवचने? बहुवचने। एकवचने किमस्ति? आत्मा। आत्मा। तो दुरात्मन शब्द है, तो किं भविष्यति एकवचने? दुरात्मा। एकदा दुरात्मा व्याधः तत्र आगच्छति। एक मिनट, मेरी यहाँ से आवाज आपको क्लियर आ रही है या कुछ डिस्टर्बेंस अनुभव कर रहे हैं आप? बारिश शुरू हुई है। ज्यादा नहीं है, सुन सकते हैं। सुन सकते हैं ना? यदि व्यवधानम् अस्ति तर्हि मां सूचयन्तु, अहं स्थानं परिवर्तयिष्यामि। आं महोदय। एकदा दुरात्मा व्याधः
तत्र आगच्छति प्रथमा विभक्ति आगच्छति गच्छति क्रियां करोति तर्हि प्रथमा विभक्ति लघुपतनकः अपश्यत् अधुना लघुपतनकः कम् अपश्यत् लघुपतनकः दुरात्मानं व्याधम् अपश्यत् अपश्यत्। तर्हि द्वितीया आम्। समीचीनम् अग्रे व्याधः एकं जालं सुंदर तत्र प्रसारयत् होगा। हाँ व्याधः प्रसारयत्। जालं प्रसारयति समीचीनं किन्तु तस्मात् पूर्वं किम् अभवत् व्याधः जालं प्रसारयति तस्मात् पूर्वम् एषः काकः किमपि चिन्तयति वा आम्। एषः किं च- व्याधः हम्म, प्राणिनः हन्ति हाँ धिकेतं व्याधं पापात्मानं व्याधम् समीचीनम् इदानीं कश्चित् होगा पक्षिणः तत्र आगच्छन्ति वायसः चिन्तयति अहं तान् बोधयामि जाले तण्डुलाः सन्ति तान् मा खादतु तान् खादितुं मा गच्छतु। समीचीनम् व्याधः सर्वाः पक्षिणः जालेन बद्ध्वा नेष्यति। हाँ सर्वान् पक्षिणः सर्वाः स्त्रीलिङ्गे सर्वान् पुल्लिङ्गे सर्वान् पक्षिणः जालेन बद्ध्वा नेष्यति हाँ सावधानः भवन्तु। हाँ तदा तत्र कानिचन नहि कश्चन कपोताः आगच्छन्ति ते तण्डुलान् खादितुम् उत्सुकाः सन्ति। समीचीनम् अस्तु उत्तमः प्रयत्न। देखिए आप लोग डरेंगे आप लोग प्रयास करने से डरेंगे तो कुछ नहीं होगा। भयं मास्तु अनावश्यकं भयं न भवन्तः प्रयत्नं कुर्वन्तु वक्तुं यदि भवन्तः वदन्ति प्रयत्नं कुर्वन्ति तर्हि निस्सन्देहं प्रथमप्रयत्नेन न जानन्ति तर्हि द्वितीयप्रयत्नेन न जानन्ति तर्हि तृतीयप्रयत्नेन कर्तुं शक्नुवन्ति। पर ऐसे चुपचाप बैठेंगे बोलेंगे नहीं तो कब सीखेंगे। कल्पनां कुर्वन्तु प्रथमा दीक्षायां भवन्तः उत्तराणि बहु उत्तमरूपेण वदन्ति स्म अतः अधुना दक्षता वर्गे सन्ति तत्र अनुभवः अस्ति पुनरपि मौनं तिष्ठन्ति तर्हि कथं कार्यं चलति वा न चलति या अब बड़े हो गए अब नाम लूंगा तभी बोलेंगे ऐसा। सर अब तो हम दक्षता वाले हैं अब आप नाम लेंगे तो ही बोलेंगे ऐसा एवं अस्ति वा। सर हमारा ऐसा होता है वो जल खाबे जैसा होता है ना। कोई बात नहीं जलम खादतु का बाधा अस्ति प्रयत्नं तु कुर्वन्तु। अहं प्रयत्नः करोमि। हाँ रमेश महोदय स्वागतम्। प्रयत्नं न कुर्वन्ति तर्हि कथं जानन्ति वदतु। अनन्तरं व्याधः तत्र आगच्छत् ते अत्र तत्र सर्वत्र पश्यति
स दृष्ट्वा चिन्तयत् ये समीचीनं स्थानम् अस्ति, अत्र निग्रह वृक्षः तरुम् उभयतः वारिः अस्ति, जलम् अस्ति, तरु उपरि अनेका पक्षिणः निवसन्ति। समीचीनं, बहु सुंदर। न्यग्रोध वृक्ष नीचे अहं जालं प्रसारयामि, तत्र पक्षिणः जाल प्रसारयामि, अनन्तरम् अहं तण्डुलान् विकर्णामि, पक्षिणः जलम् अस्ति आगच्छति, पक्षिणः तण्डुलान् पश्यन्ति, ते तण्डुलान् खादित्वा वृक्ष अधः सम्यक् अस्ति, उत्तमम्। अस्तु, उत्तमः प्रयत्नः। ते तण्डुलान् खादितुम् अधः आगमिष्यन्ति, जाले पतिष्यन्ति, अहम जालेन बद्ध्वा नेष्यामि। कथा को वैसा ही बोलना जरूरी नहीं है, कहानी कहानी होती है, स्वस्य शब्देषु वक्तुं शक्नुमः, किन्तु आवश्यकं किमस्ति, अत्र अजन्त शब्दानां प्रयोगं वयं कुर्मः इति अनिवार्यम्। प्रथमा विभक्ति द्वितीया विभक्ति इति पाठ्यबिन्दु अस्ति, तेषां शब्दानां प्रयोगः अधिकाधिकः भवतु। अभी आपको एक होमवर्क दे रहा हूं सभी के लिए, करेंगे आम अथवा न? एकम गृह कार्यम वदामि, सर्वे करिष्यन्ति? हाँ, करना है, घर जाकर के घर में जो भी है किसी भी सदस्य को पकड़िए, जिम्मेवारी आपकी, अब किसको पकड़ना है, पकड़ करके ये कहानी आपको अभिनय के साथ उनको सुनानी है। पुस्तक देख करके पढ़िए, चिंता नहीं है, पुस्तकम दृष्ट्वा वदन्तु, किंतु अभिनयेन सह, अभिनय के साथ आपको सुनानी है। सुनाने के लिए रास्ते दो हो सकते, एक सरल शब्दों में, प्रथमा विभक्ति द्वितीया विभक्ति अजंत की जगह अकारांत इकारांत शब्दों का प्रयोग कीजिए। आप जो प्रथमा दीक्षा में हमने पढ़े उसमें भी आप चलेगी। एक बार कहानी आप उन सरल शब्दों में सुनाइए, किंतु संस्कृतेन वदन्तु। इसी कथा को अपने तरफ से आप, तरु शब्द आया तो आप उसकी जगह वृक्ष शब्द से प्रयोगम कुर्वन्तु, चलति, चिंता नास्ति। एकवारं सरल शब्देषु एतां कथां श्रावयन्तु, और सुनाते हुए यदि संभव हो तो वीडियो रिकॉर्ड कीजिए। क्या करना है, मोबाइल से वीडियो रिकॉर्ड कीजिए, और वो वीडियो आपको यूट्यूब पे नहीं डालना है, मुझे नहीं भेजना है। उस वीडियो को आप स्वयं सुनिए, किसी को नहीं सुनाना, आपको स्वयं सुनना है। और आप सुनेंगे तो आपको पता चलेगा आप बोलते समय क्या भाव कैसे व्यक्त कर रहे थे, कैसे आपके हाव भाव थे, कैसे आप शब्दों का उच्चारण कर रहे थे, कहाँ पर डर रहे थे। मन में तो वो शब्द था, लेकिन बोलते समय आपका ध्यान उस डर पे होता है, उस शब्द के ज्ञान पर नहीं होता है। तो बाद में आपको सुनने को मिलेगा, तो आप सुनिए। द्वितीया विभक्ति, तृतीया विभक्ति, और आज हम पढ़ रहे चतुर्थी विभक्ति। ये तीनों विभक्ति के 4 पेज की कहानी है। 4 पेज मतलब कि 10 मिनट अधिकतम। तो 10 मिनट की कहानी आपको पढ़ करके सुनानी है। आपकी सुविधा के लिए इस कहानी का जो पीडीएफ है मैं आपको भेज दूंगा, कहानी का पूरा पीडीएफ आप उसकी सहायता भी ले सकते हैं। ठीक है, करिष्यन्ति अद्य कह कह करोति, चैट बॉक्स मध्ये आम न लिखन्तु। अद्य अहम एकम
गृहजनम अथवा मित्रम, सखीम, पुत्रम, पुत्रीम अथवा अन्यम कमपि एकाम एताम कथाम श्रावयामि। एकः द्वौ त्रयः प्राप्ति ही अश्विनी महोदया बाला महोदय। देखिए कुछ हमें चीजें होती है, अभ्यास करनी पड़ेगी। एक बार प्रयत्न किया नहीं आया तो हम थोड़ा सा अभ्यास करने का तरीका बदल ले। सीधे तरीके से नहीं आया तो अंगुली टेढ़ी करते हैं ना घी निकालने के लिए। तो कुछ समझ में नहीं आया तो हमें तरीका बदलना है। हम किस तरीके से कर पाते हैं ये हमें सोचना है। पढ़ाई करनी ये हमारा उद्देश्य है, कैसे करते हैं उसके लिए क्या उपाय अपनाते हैं दूसरा चीज। और कथा को कथा के रूप में आप अभी कठिन शब्द प्रयोग मत कीजिए, अजंत हलंत पे मत जाइए। आप सरल कथा को सरल शब्दों में सरल संस्कृत में बोलिए, चलेगा। आप वृक्ष शब्द प्रयोग कीजिए, तरु को छोड़ दीजिए। दुरात्मानम व्याधम को छोड़ दीजिए, दुष्टः व्याधः, दुर्जनः व्याधः, इतना कर सकते हैं। ठीक है, दुरात्मा का पर्यायवाची शब्द ढूंढिए, दुर्जनः, दुष्टः, खलः। तो इस तरह के शब्दों का, सरल शब्दों का प्रयोग करके उस कहानी को आप बोलिए। सरल शब्दों में यदि आपने बोल लिया तो कठिन में बोलना आपके लिए आसान होगा, अजंत हलंत में बोलना आसान होगा। पर कंसेप्ट आपके मस्तिष्क में स्पष्ट होना चाहिए, क्लियर होना चाहिए। तो उसके लिए ये प्रयत्न करना है। इस कहानी को आप बोल करके वैसा का वैसा पढ़ के सुनाइए तो भी चलेगा। आप सरल शब्दों में परिवर्तित करके बोलना चाहते हैं तो भी चलेगा, दोनों चीजें चलेगी। लेकिन किसी एक परिवारजन को लेना है, किसी एक मित्र को, आप किसी को भी ले सकते हैं। यही वर्ग में आपस में दो लोग मिल करके, जैसे उन्नति जी है और हंसा जी है, तो दोनों आपस में एक दूसरे को सुना सकते हैं। रमेश महोदय है और अक्षय महोदय है अथवा पुष्पा महोदया है, दोनों एक दूसरे को सुना सकते हैं। कोई भी किसी को सुनाइए, किसको सुनाना ये चयन आपका है। एक को सुनाना है, दूसरे को सुनना है। और सुनाते समय हो सके तो वीडियो रिकॉर्डिंग कर लीजिए, ठीक है। इतना काम आपको करना है। वीडियो यदि आप आपस में कॉल पे सुनाएंगे तो वीडियो रिकॉर्डिंग करना संभव नहीं होगा, लेकिन कॉल रिकॉर्डिंग की सुविधा आपके पास रहती है। यदि आप जनरल कॉल करते हैं तो कॉल रिकॉर्डिंग आप कर सकते हैं। स्क्रीन रिकॉर्डिंग की सुविधा होती है आपके पास, मोबाइल में स्क्रीन रिकॉर्ड कर सकते हैं। तो आप देखिए कैसे रिकॉर्ड करना है, ठीक। अथवा आप यहाँ से जब बोलते हैं तो दूसरे मोबाइल से पास वाला व्यक्ति को आप कह सकते हैं, वो रिकॉर्ड कर सकते हैं। और वो रिकॉर्ड केवल इसलिए है कि आप जो बोलते हैं उस समय आपको पता नहीं चल रहा आप क्या गलती कर रहे हैं। आप जब बोलते हैं तब हमारा ध्यान बोलने में होता है, हमारा ध्यान कुछ शब्दों की ओर जाता है, पूरे हमारे हाव भाव की ओर नहीं जाता है। जब हम उस चीज में अभ्यस्त हो जाते हैं तब हम पकड़ पाते हैं हम क्या बोल रहे हैं, कैसे बोल रहे हैं, बोलते समय हमारे चेहरे पे क्या भाव थे, कहाँ हम मुस्कुरा रहे थे, कहाँ गंभीर हो गए थे, कहाँ डर गए थे, ये सब चीजें। तो वीडियो इन चीजों को रिकॉर्ड करेगा और आपको बताएगा कि आप जब बोल रहे थे आपके माइंड में ये चित्र ऐसा था, लेकिन बोलते समय वास्तविक स्थिति आपकी ये थी। तो उसको फिर आप क्लियर देखने के बाद सुधार कर सकते। अच्छा, मुझे ऐसा लग रहा था, मैं ऐसा बोल रहा था, तो मेरे हाव भाव ऐसे थे, तो उसको आप सुधार कर सकते हैं। और आप प्रयत्न करेंगे 2 से 3 बार, ज्यादा की जरूरत नहीं है, 2 से 3 बार में आप बहुत अच्छा सुधार कर पाएंगे, ठीक है। तो ये थोड़ा सा मैंने विषय से हट करके कुछ बातें आपके सामने रखी है। पर भवताम आत्मविश्वासः आवश्यकः अस्ति। वयं दक्षता छात्राः स्मः, अतः अस्माकम् आत्मविश्वासः अधिकः आवश्यकः। प्रयत्नं कुर्मः तर्हि असंभवं नास्ति। प्रायः सर्वे अपि आम इति लिखितवन्तः। और जिन्होंने नहीं लिखा उनका क्या समझूं? मौनम स्वीकृति लक्षणम नहीं, आम स्वीकृति। हाँ, ठीक है। मुक्ति ही नास्ति, मुक्ति ही नास्ति। करेंगे, लिखना नहीं आता है। हाँ, अस्तु, चिंता नास्ति। तर्हि एतं प्रयोगं कुर्वन्तु। अद्य केवलम अहं कथां पाठयामि अग्रे। आप कुछ चीजें नई है, आप बोलेंगे नहीं तो नहीं आएगा। 1 बार बोलिए, 2 बार बोलिए, 3 बार बोलिए, बोलने से ही आएगा, ठीक। तो ये प्रयोग आप कीजिए। अस्तु। मित्र संप्राप्तिः। किं नाम नगरी अस्ति? कांची नाम नगरी अस्ति। कांची नगरीं निकषा एकः न्यग्रोध तरुः अस्ति।
तत्र बहवः पक्षिणः निवसन्ति, तेषु पक्षिषु एकः लघुपतनकः अपि तत्र निवसति। प्रतिदिनं ते सुखेन जीवनं यापयन्ति, किन्तु एकवारस्य घटना अस्ति। एकवारं लघुपतनकः किं पश्यति, तत्र एकः दुष्टः व्याधः आगच्छति, दुरात्मा व्याधः आगच्छति, पापात्मा व्याधः आगच्छति, दुर्मनाः व्याधः आगच्छति। अब इनमें से कोई भी एक वाक्य आप बोल सकते हैं। एकः दुर्मनाः व्याधः आगच्छति, आगच्छति क्रियापदम, अतः प्रथमा विभक्ति। दुर्मनाः, दुष्टः, दुर्जनः, दुरात्मा, पापात्मा, प्रथमा विभक्ति। व्याधः आगच्छति। लघुपतनकः तं व्याधं पश्यति, व्याधं पश्यति, अतः पश्यति, कः पश्यति, लघुपतनकः, अतः लघुपतनकः पश्यति, अत्र प्रथमा विभक्ति अस्ति। लघुपतनकः पश्यति, अत्र प्रथमा विभक्ति अस्ति। किन्तु लघुपतनकः कं पश्यति, दुरात्मानं व्याधं। लघुपतनकः दुरात्मानं व्याधं पश्यति। सः व्याधः किं करोति, सः व्याधः हस्ते जालं स्वीकृत्य, द्वितीय हस्ते तण्डुलान् स्वीकृत्य च आगच्छति। यदि कस्यचित् व्याधस्य हस्ते तण्डुलाः सन्ति, किमपि अस्ति, तर्हि तस्य कः अर्थः, यत् सः तण्डुलान् विकीरिष्यति, जालं प्रसारयिष्यति, अपि च अत्र ये पक्षिणः सन्ति तान् गृहीत्वा नेष्यति। व्याधः जालं किमर्थं प्रसारयति, पक्षिणः ग्रहीतुम्। व्याधः पक्षिणः ग्रहीतुं जालं प्रसारयति, अतः सः काकः किं चिन्तयति, ओ एषः दुष्टः व्याधः अस्ति, दुष्टं व्याधं धिक्। सर्वप्रथमं कमपि किमपि अनुचितं कार्यं यदि वयं पश्यामः तर्हि किं भवति, तं कार्यं प्रति घृणा भवति, धिक्कार भावना भवति जागृता। समाज में भी यदि हम कोई काम देखते हैं, अनुचित कार्य हो रहा है, तो उस कार्य के प्रति हमारे मन में घृणा अथवा तिरस्कार का भाव आता है। किंतु किम एतेन घृणावचनेन, धिक्कार वचनेन किम प्रयोजनम, केवल मैं इसकी निंदा करके छोड़ दूंगा, कड़ी निंदा भी कर देंगे, उस निंदा करने मात्र से क्या होगा, कुछ नहीं होगा। तो फिर क्या करना चाहिए, स्वस्य कर्तव्य पालनम। काकः चिन्तयति अहं सर्वान् पक्षिणः बोधयामि, अहं किं करोमि, सर्वान् पक्षिणः कर्तव्यं बोधयामि। एषः व्याधः आगच्छति, सावधानाः तिष्ठन्तु, एतस्य वचनेषु विश्वासं न कुर्वन्तु। किमर्थम्, एतस्य कथनी तथा करणी भिन्ना भिन्ना अस्ति। एषः वदति किमपि किन्तु करोति भिन्नम्। एतस्य हस्ते जालम् अस्ति, तण्डुलाः सन्ति, तर्हि एषः भवतां भोजनदानार्थं न आगच्छति। लोग जैसे खाने के लिए आपको दाना डालते हैं, तो ये दाना डालने के लिए नहीं आ रहा है, किंतु हस्ते जालम स्वीकृत्य आगच्छति, पक्षिणः ग्रहीतुम् आगच्छति, अतः सावधानाः तिष्ठन्तु। सर्वे पक्षिणः सावधानाः तिष्ठन्ति। यदा दुरात्मा व्याधः जालं प्रसारयति, तण्डुलान् विकीरति, पुनरपि कोऽपि पक्षी तत्र खादितुं न गच्छति। किमर्थं, ते सर्वे लघुपतनकस्य वाचं स्मरन्ति। किन्तु दूरतः एकः कपोतराजः आगच्छति, तस्य मित्राणि, तस्य परिवारजनाः सर्वे कपोताः यदा जालं प्रति गच्छन्ति, तदा लघुपतनकः तान् अपि बोधयति, किन्तु ते सर्वे बुभुक्षिताः सन्ति, अतः वचनं न स्मरन्ति, न शृण्वन्ति। खादितुं जाले पतन्ति, जालेन बद्धाः भवन्ति। अधुना किं भवति, यदा जालेन बद्धाः भवन्ति, तदा सर्वेषां बोधः भवति, ओ लघुपतनकः सम्यक् वदति स्म, वयं तस्य वचने विश्वासं न कृतवन्तः,
अतः दुर्दशा अभवत्, जीवनं संकटे पतितम्। किन्तु किं भवति? चित्रग्रीवः वदति मम एकः मित्रम् अस्ति, एकः सखा अस्ति, एकः सुहृद् अस्ति, हिरण्यकः। सः मूषिकः अस्ति, जालकर्तनं कर्तुं जानाति। जीवने बहूनि मित्राणि भवन्ति, किन्तु एतस्मिन् आपत्ति समये कः सहायतां करोति? जालकर्तनस्य कार्यं सर्वे कर्तुं न शक्नुवन्ति, तर्हि यः करोति तादृशं मित्रं हिरण्यकं स्मरति। सर्वे मिलित्वा जालं स्वीकृत्य हिरण्यकस्य गृहं गच्छन्ति, बिलं प्रति गच्छन्ति। व्याधः दूरतः पश्यति, सर्वे कपोतः जालमपि स्वीकृत्य गच्छन्ति। ओ, सः पृष्ठतः धावति, किन्तु पक्षिणः आकाशमार्गेण गच्छन्ति, शीघ्रमेव दूरं गच्छन्ति। व्याधः पृष्ठतः गन्तुं न शक्नोति, चलित्वा गच्छति अतः। किन्तु लघुपतनकः पश्यति, एते सर्वे कुत्र गच्छन्ति, जालं स्वीकृत्य किं करिष्यन्ति, एतेषां योजना का अस्ति इति पश्यामि। अतः लघुपतनकः अपि उड्डयनं कृत्वा तेषां पक्षिणां पृष्ठतः गच्छति। यदा लघुपतनकः पश्यति एते सर्वे एकस्य बिलस्य समीपं गच्छन्ति, तत्र अवतरन्ति, तत्र एकः मूषकः आगच्छति, जालं कर्तयति। तर्हि तस्य आश्चर्यं भवति। कस्य आश्चर्यं भवति? लघुपतनकस्य, वायसस्य। ओ, एवमपि जीवने सम्भवति। आपत्कालः अस्ति, जीवनं कष्टे अस्ति, वयं धैर्यं न त्यजामः, उत्तमं मित्रं स्मरामः, तर्हि जीवने एवं विपत्ति भवति, तस्य विनाशः अपि सम्भवति, पुनर्जीवनमपि प्राप्तुं शक्नुमः इति सः चिन्तयति। अपि च मूषिकस्य सद्व्यवहारेण, सद्वृत्त्या लघुपतनकः प्रसन्नः भवति। प्रसन्नः भवति तर्हि तस्यापि इच्छा भवति, मम अपि जीवने उत्तमं मित्रम् आवश्यकम्। कदाचित् अहमपि विपत्ति मध्ये भवामि, संकटे भवामि, तर्हि मम सहायतां कः करिष्यति? अतः जीवने मम समीपे उत्तमं मित्रम् आवश्यकम्। अधुना पर्यन्तं नास्ति, तर्हि अहम् एतेन हिरण्यकेन सह मित्रतां करोमि इति चिन्तयति। तस्य गृहद्वारसमीपं गच्छति। हिरण्यकं वदति, भो हिरण्यक, मम नाम लघुपतनकः, भवतः नाम हिरण्यकः खलु? अहं भवतः व्यवहारेण प्रसन्नः अस्मि। किं भवान् मया सह मित्रतां करिष्यति? अहं भवता सह मित्रतां कर्तुम् इच्छामि। अहं भवतः व्यवहारं दृष्टवान्, भवान् कपोतानां जालकर्तनं कृतवान्, तेषां सहायतां कृतवान्। अतः अहं भवता सह मित्रतां कर्तुम् इच्छामि। तदा तृतीया विभक्त्याः पाठ्यबिन्दुः अस्ति। अतः एषः हिरण्यकः तं बोधयति, आवयोः वैरिणोः परस्परं मित्रता कथं? भवान् मम वैरी अस्ति, भवता वैरिणा सह अहं मित्रतां कर्तुं न शक्नोमि। मम जीवनं कष्टे भवति, संकटे भवति, अतः अहं मम जीवनं संकटे न योजयामि। तदा लघुपतनकः वायसः पृच्छति, अधुना तु अहं भवता सह प्रथमवारं मिलितवान्, भवतः दर्शनमपि नास्ति, कथम् आवयोः वैरम्? तर्हि हिरण्यकः बोधयति, वैरं केवलं परस्पर दर्शनेन एव भवति इति अनिवार्यं नास्ति। कदाचित् वैरम् अदृष्टमपि भवति, जन्मना वैरमपि भवति, दर्शनं विनापि वैरं भवति, स्वाभाविकं वैरम् इति वक्तुं शक्नुमः। एकं नैमित्तिकं वैरं भवति, निमित्तेन दर्शनं भवति, युद्धं भवति, केनचित् कारणेन द्वेषभावः, तत् नैमित्तिकं वैरं। किन्तु आवयोः स्वाभाविकं वैरम् अस्ति, अत्र निमित्तम् अस्ति, तर्हि तद्वैरं तु कदाचित् शान्तमपि भवति, किन्तु जन्मना वैरं समाप्तं न भवति। काकस्य मूषिकस्य, काकानां मूषिकैः सह वैरम् अस्ति, तद् जन्मना वैरम् अस्ति। एवमेव बहूनि वैराणि भवन्ति, वयं पठितवन्तः, केषां कैः सह वैरं भवति इति। तर्हि अहं भवती विश्वासं कर्तुं न शक्नोमि।
लघुपतनकः वदति ओ भवतः जीवनस्य कष्टमस्ति एवं चिन्तयति वा तस्य समाधानं करोमि अहम् यत्र इच्छाशक्तिः भवति तर्हि तत्र अन्यः अपि मार्गः मिलति अस्तु अहं भवतः जीवनस्य सुरक्षाविषये अनुबन्धं करोमि व्रतं करोमि अहं भवान्तं कदापि न वदिष्यामि भवान् बिलात् बहिः आगच्छतु यदि भवान् बिलात् बहिः आगच्छति तदा भवतः जीवने कष्टं भवति भवान् अन्तः तिष्ठतु केवलं मया सह सुभाषितगोष्ठीं करोतु वयं सम्यक् सुरक्षिताः भूत्वा चर्चां करिष्यामः भवान् स्वस्य बिले तिष्ठतु अहं बिले अन्तः न प्रवेष्टुं शक्नोमि भवान् बहिः मा आगच्छतु तर्हि भवतः जीवनं सुरक्षितम् आवयोः चर्चा संगोष्ठी चलिष्यति परस्परम् एवमेव दिनानि यापयन्ति अनन्तरं कालेन सः हिरण्यकः विश्वासं करोति वायसे विश्वासं करोति बहिरागच्छति परस्परं गमनागमने अपि कुरुतः किन्तु तेषां सुखम् इतोपि वर्धते एतादृशी स्थिति मध्ये एकदा लघुपतनकः वायसः हिरण्यं मूषिकम् अवदत् अग्रे किं भवति वयं पठामः एकदा लघुपतनकः हिरण्यकः लघुपतनकः वायसः हिरण्यकं मूषिकम् अवदत् किम् अवदत् भो मित्र अत्र बहूनि दिनानि अभवन् मम अहं प्रथमं तत्र न्यग्रोधतरु समीपे निवसामि स्म अधुना अत्र प्रदेशे निवसामि भवता सह किन्तु एषः प्रदेशः मह्यं न रोचते रोचते अर्थे का विभक्ति भवति चतुर्थी विभक्ति बिंदु चतुर्थी विभक्ति एषः प्रदेशः मह्यं न रोचते किमर्थम् अहं यत्र निवसामि तत्र पर्याप्तं जलम् आसीत् हरित प्रदेशः आसीत् तत्र भोजनादि व्यवस्था उत्तमा आसीत् किन्तु अस्मिन् देशे अनावृष्टिः अस्ति वृष्टिः नास्ति एतस्मिन् वर्षे अतः दुर्भिक्षम् अभवत् दुष्काल की स्थिति अकाल की स्थिति वृष्टिः द्विविधा भवति अतिवृष्टिः अनावृष्टिः द्वे अपि प्रकारस्य वृष्टिः अनुचिते समवृष्टिः भवति तदा एव सुखकरी तर्हि अतिवृष्टिः भवति तर्हि यथा अधुना सर्वत्र अस्ति देशे स्थितिः तथा भवति अनावृष्टिः भवति तर्हि वृष्टिः न अस्ति अतः अन्नस्य उत्पत्तिः न भवति देशे दुर्भिक्षं भवति तर्हि अधुना सर्वत्र अनावृष्टि कारणेन अनावृष्ट्या का विभक्ति अस्ति तृतीया एकवचन अनावृष्टि पुल्लिंग शब्द अथवा स्त्रीलिंग शब्द स्त्रीलिंग शब्दः स्त्रीलिंग शब्द कथम नपुंसकलिंगम दुर्भिक्षं अनावृष्ट्या इति शब्दं पृच्छामि अहं स्त्रीलिंगम् अस्ति स्त्रीलिंग शब्द कथं स्त्रीलिंग पुल्लिंग शब्द अस्ति ह्रस्वैकारान्त स्त्रीलिंग शब्दः इसे वृष्टया हाँ और यदि पुल्लिंग शब्द होता तो क्या रूप बनता वृष्टेन वृष्टिना तो तृतीया शब्द अस्ति स्त्रीलिंग शब्द तृतीया विभक्ति अनावृष्टि कारणेन देशे भयंकरं दुर्भिक्षम् अभवत् बुभुक्षिताः जनाः किं कुर्वन्ति पक्षिभ्यः बलिम् अपि न यच्छन्ति बलि इत्युक्ते पक्षिणां कृते भागः वयं यदा रोटिकां पचामः गृहे माता रोटिकां पचति तर्हि किं करोति सा प्रथमं भागं गोः कृते ददाति एकां रोटिकां गोः कृते पुनः शुनकानां कृते पुनः पक्षिणां कृते अन्नम् अथवा रोटिकां किमपि ददाति तर्हि दिने प्रथमः भागः पशुपक्षिणां कृते भवति अनन्तरं वयं खादामः तर्हि पशुपक्षिणां कृते यं भागं वयं स्थापयामः तस्य नाम अस्ति बलि आजकल बलि का अर्थ हमने उल्टा कर दिया पहले हम बलि देते थे तो क्या करते थे पक्षियों के खाने के लिए हम हिस्सा निकालते थे लेकिन आजकल परंपरा क्या कर दी समाज ने पक्षियों को जिनको खिलाते थे उन्हीं को खाने के लिए उनकी बलि देने लग गए तो ये परिवर्तन हो गया
तो पक्षिभ्यः बलिम अपि न यच्छन्ति, न प्रयच्छन्ति, पक्षियों के लिए खाने को कुछ नहीं दे रहे हैं। अकाल हो गया है, दुष्काल हो गया है, अनाज नहीं है, खुद के खाने के लिए नहीं है, तो पक्षियों को, पशुओं को कैसे देंगे? तर्हि बुभुक्षिताः जनाः पक्षिभ्यः बलिम अपि न यच्छन्ति, गोभ्यः अग्राशनम, अग्राशनम इत्युक्ते अग्र अशनम, अशनम इत्युक्ते भोजनम, अग्र अर्थात पहले, खाने से पहले जो पहला भाग होता था वो गाय को देते थे, उसको अग्राशनम बोलते हैं। आपने शब्द सुना होगा। अन्ना हजारे जी ने क्या किया था? अनशन। गोवा में गोग्रास बोलते हैं महोदय। हाँ, गोग्रास बोलते हैं। अनशनम, अन्ना हजारे जी ने क्या किया था सरकार के विरुद्ध? अनशन। तो अनशन मतलब क्या है? भोजन नहीं खाना, बिना खाने खाए रहना। हाँ, तो अशन कहते हैं भोजन को। अशन मतलब क्या है? अशनम इत्युक्ते किम? भोजनम। और अनशनम अर्थात न भोजनम, खाना और नहीं खाना। अभी हमने समझा था ना, इष्ट विपरीतम अनिष्टम, उचितम विपरीतम चितम अनुचितम, अशनम विपरीतम अनशनम। अनशनम। अनशन, तो अनशन मतलब नहीं खाना, और ये अनशन में से अन शब्द को निकाल देते हैं। अनशन में से अन शब्द को निकाल देते हैं, यहां पर अग्र शब्द लिख देते हैं। क्या लिख देते हैं? अग्रासनम। अग्र अशनम, अग्र मतलब पहले, आगे। अग्र अशनम, गाय के लिए जो दिया जाता है वो पहले दिया जाता है, बाद में हम खाते हैं, तो अग्रासनम। गोग्रास कहते हैं गाय के लिए जो ग्रास या हिस्सा निकाल के रखते हैं। तो गोभ्यः अग्रासनम न यच्छन्ति, गोभ्यः का विभक्ति ही चतुर्थी बहुवचनम। पक्षिभ्यः बलिमपि न यच्छन्ति, पक्षिभ्यः का विभक्ति ही चतुर्थी बहुवचन। हाँ, चतुर्थी एकवचने द्विवचने बहुवचने रूपाणि कोऽपि वदति वा पक्षी शब्दस्य? पक्षिणे पक्षिभ्यां पक्षिभ्यः, पक्षिणे पक्षिभ्यां पक्षिभ्यः, पक्षिभ्यः चतुर्थी बहुवचनम, गवे गोभ्यां गोभ्यः चतुर्थी। गृहस्थाः वटुभ्यः सन्यासीभ्यः अतिथिभ्यः च भिक्षां न यच्छन्ति। जनाः किं कुर्वन्ति? गृहस्थाः जनाः वटुभ्यः सन्यासीभ्यः अतिथिभ्यः च अधुना भिक्षामपि न यच्छन्ति। चतुर्थी विभक्ति अस्ति वा अस्मिन् वाक्ये कुत्रापि? वटुभ्यः सन्यासीभ्यः अतिथिभ्यः। सन्यासीभ्यः अत्र किं प्रातिपदिकम्? सन्यासिन। तर्हि चतुर्थी विभक्ति कथं भवति सन्यासिन शब्दस्य? सन्यासिने सन्यासीभ्यां सन्यासीभ्यः। अस्तु, अतिथिभ्यः अत्र किं प्रातिपदिकम्? अतिथि। अत्र इकारांत शब्द अस्ति, तर्हि चतुर्थी विभक्ति कथं भवति अत्र? चतुर्थी एकवचने किं भवति? अतिथये अतिथिभ्यां अतिथिभ्यः। सुंदरम। अतिथये किं भवति? अतिथये अतिथये
अतिथिभ्याम अतिथिभ्यः अतिथये चतुर्थी वटुभ्यः तो उकारांत शब्द अस्ति वटु समीचीनम् निर्धनाः धनवद्भ्यः द्रुह्यन्ति निर्धनाः धनवद्भ्यः द्रुह्यन्ति कृषकाः वणिक्भ्यः द्रुह्यन्ति द्रुह्यन्ति अर्थे का विभक्तिः चतुर्थी हाँ कस्मिन् कस्मिन् अर्थे चतुर्थी भवति सुंदर कृत्यति द्रुह्यति इच्छति ईर्ष्यति स्पृह्यति असूयति असूयति एतेषां क्रियापदानां ये चारों क्रियापद लगभग ईर्ष्या द्वेष अर्थ के हैं एतेषां चतुर्णाम् अपि क्रियापदानां यदा प्रयोगः भवति तदा चतुर्थी विभक्तिः भवति द्वेष द्रोहवाचक क्रियापद है तर्हि निर्धनाः धनवद्भ्यः द्रुह्यन्ति कृषकाः वणिक्भ्यः निर्धनाः किं कुर्वन्ति धनिकेभ्यः धनवद्भ्यः द्रुह्यन्ति किमर्थं धनिकजनानां समीपे धनम् अस्ति किन्तु ते दानं न कुर्वन्ति निर्धनाः जनाः सन्ति ते धनं विना तेषां मृत्युः भवति जीवने कष्टं भवति अतः ते निर्धनाः धनवद्भ्यः द्रुह्यन्ति कृषकाः किं कुर्वन्ति कृषिं कृत्वा वणिक्भ्यः अन्नं यच्छन्ति किन्तु वणिजः किं कुर्वन्ति वणिजः कृषकेभ्यः अन्नस्य धनं न यच्छन्ति अतः धनिकाः कृषकाः वणिक्भ्यः द्रुह्यन्ति प्रजाः असूयन्ति प्रजाः बहुवचनमस्ति प्रजा असूयति प्रजे असूयतः प्रजाः असूयन्ति प्रजा बहुवचनमस्ति अधिकांश रूपेण प्रजा शब्द बहुवचने एव प्रयुक्तः भवति प्रजा एका नास्ति अनेका भवति प्रजा अतः प्रजाजनाः राज्ञे असूयन्ति राज्ञे का विभक्ति अस्ति चतुर्थी हाँ कथं भवति रूपाणि राज्ञे राजभ्यां राजभ्यः प्रजाः राज्ञे असूयन्ति अत्र जीवनं बहु कष्टकरमेव एतत् वाक्यं कः वदति वायसः कं प्रति वदति मूषिकं प्रति वदति यद् अत्र दुर्भिक्षम् अस्ति अतः जनाः पक्षिभ्यः बलिं न यच्छन्ति गोभ्यः गोग्रासं न यच्छन्ति वटुजनाः सन्यासीजनाः अतिथिजनाः च भोजनार्थं गच्छन्ति तर्हि गृहस्थाः वटुभ्यः सन्यासीभ्यः अतिथिभ्यः भोजनं वा भिक्षां न यच्छन्ति धनिकाः सन्ति तेभ्यः निर्धनाः द्रुह्यन्ति वणिजः सन्ति तेभ्यः वणिक्भ्यः कृषकाः द्रुह्यन्ति प्रजाः राज्ञे असूयन्ति एवं प्रकारेण अत्र जीवनं बहु कष्टकरम् अस्ति जीवनम् अधुना सरलं नास्ति बहु आपत्तिमयम् अस्ति विपत्तियुक्तम् अस्ति अतः अहं जीवनवृत्त्यै अन्यत्र गन्तुम् इच्छामि अत्र निवसितुं न इच्छामि मम इच्छा नास्ति यद् अधुना अहम् अत्र निवसामि किन्तु भवता सह मम मित्रता अस्ति अहं भवन्तं त्यक्तुं न इच्छामि अतः भवता सह वार्तां करोमि अस्तु अग्रे पश्यामः किं वदति मन्थरकः एकः इतोपि नूतनः अत्र आगच्छति तर्हि एषः किं वदति
लघुपतनकः मम अपि एकः मित्रम् अस्ति, एकः सखा अस्ति, तस्य नाम मन्थरकः अस्ति। सः कुत्र निवसति? दक्षिणापथे, दाक्षिणात्य जनपदे एवमेव दक्षिणापथे, दक्षिण मार्गे, दक्षिणापथे एकस्मिन् सरसि एकः सरः, एकं सरः अस्ति, एकः सरोवरः अस्ति। तस्मिन् सरसि मम सखा, मम मित्रं मन्थरकः नाम कच्छपः निवसति। लघुपतनकः किं वदति? मम एकं मित्रमस्ति मन्थरकः, सः कच्छपः अस्ति, तत्र सरोवरे सः निवसति। इतः दूरे किन्तु दक्षिणमार्गे तस्य निवासस्थानम् अस्ति, सरोवरः। मयि तस्य महती प्रीतिः अस्ति। प्रीति, स्नेहः, विश्वास, श्रद्धा, एतेषाम् अर्थे का विभक्ति भवति? सप्तमी विभक्ति। अहम शब्दस्य सप्तमी भवति मयि। मयि तस्य महती प्रीतिः अस्ति। कस्य कस्मिन् प्रीतिः अस्ति? महती प्रीतिः अस्ति। महती प्रीति, कस्य महती प्रीतिः अस्ति? वायुसस्य कच्छपस्य महती प्रीतिः अस्ति। कच्छपस्य कस्मिन् महती प्रीतिः अस्ति? मन्थरकस्य कस्मिन् महती प्रीतिः अस्ति? वायसं प्रति महती प्रीतिः अस्ति। वायसं प्रति न, विभक्ति का अस्ति सप्तमी। वायसे। हाँ, मन्थरकस्य वायसे महती प्रीतिः अस्ति, अथवा मन्थरकस्य लघुपतनके महती प्रीतिः अस्ति। कच्छपस्य वायसे महती प्रीतिः अस्ति। मन्थरकः एतस्य नाम, तथा लघुपतनकः वायसस्य नाम। तर्हि मन्थरकस्य लघुपतनके अथवा कच्छपस्य वायसे महती प्रीतिः अस्ति। अतः अहं तत्र गमिष्यामि। तत्र सरोवरः अस्ति, तत्र जलं सम्यक् अस्ति इति चिन्तयामि, अतः अहं तत्र गमिष्यामि, गन्तुम् इच्छामि। हिरण्यकः अवदत्, भो मित्र, अहमपि तव सुहृदः दर्शनाय चलिष्यामि। सुहृदः इति षष्ठी विभक्ति एकवचनम् अस्ति। हलन्त शब्द अस्ति सुहृद। सुहृद शब्द हलन्त अस्ति, षष्ठी विभक्ति भवति सुहृदः। मरुत् शब्द षष्ठी विभक्ति किं भवति? मरुतः। वाच शब्द अस्ति, षष्ठी विभक्ति किं भवति? वाचः। तपस् शब्द अस्ति, तपस्, षष्ठी विभक्ति किं भविष्यति? इत्युक्ते अह आगच्छति, उस हलन्त शब्द में अह जुड़ जाएगा। सुहृद, सुहृदः। मरुत्, मरुतः, पुल्लिंग शब्द हुए तो। वाच शब्द स्त्रीलिंग है, किंतु वाच, वाचः। तपस् नपुंसकलिंग, तपसः। किमपि भवतु, अह इति आगच्छति। तर्हि अहमपि तव मित्रस्य मन्थरकस्य दर्शनाय चलिष्यामि। प्राक्तनं दुःखं, प्राक्तनं पहले का या पिछला? हाँ, अद्य, अद्य, अद्यतनम्, अद्य, अद्यतनम्, पूर्व, पूर्वतनम्, प्राक्, प्राक्तनम्। एवमेव सनातन इति अपि शब्द अस्ति, समान एव, सनातनम्। तर्हि प्राक्तनं, पूर्वतनं दुःखं मह्यं न रोचते। मम अपि काचित् पूर्वं दुःखकथा अस्ति, तत् दुःखं न रोचते। स्व आत्मने, स्वात्मने, स्वात्मने अत्र प्रातिपदिकं किम् अस्ति?
मन स्व आगे लगाए स्व आत्मन स्वात्मन। तो स्वात्मन शब्द चतुर्थी स्वात्मने असूयामी, अहम स्वयं आत्मने एव असूयाम करोमि। अपने साथ ही मैं असूया करता, मुझे खुद से ही घृणा होती। कभी कभी हम कहते हैं ना कि मैं कभी कभी इस घटना को याद करता, मुझे अपने आप से ही घृणा हो जाती है, असूया हो रही। हम दूसरों से द्वेष करते, लेकिन कभी कभी हमें कुछ बात से स्वयं से ही बुरा लगने लगता है। तो स्वात्मने असूयामी, ऐसा कब होता है? जब हम खुद को असहाय पाते हैं, खुद को निस्सहाय निर्बल अनुभव करते, कुछ कर नहीं सकते हैं, सोचते बहुत है लेकिन कर नहीं पाते, तो अपने आप से ही घृणा होती या तिरस्कार होने लगता है। तत्र गत्वा भवते सर्वं श्रावयिष्यामि, अहमपि भवता सह भवतः सुहृदः दर्शनाय आगच्छामि, तत्र आगत्य सर्वं मम पूर्वतनं दुःखं प्राक्तनं दुःखं श्रावयिष्यामि। वायसः हिरण्यकं, वायसः लघुपतनकः, मूषिकं हिरण्यकं स्वस्य पृष्ठस्य उपरि उपवेश्य, उपविश्य अर्थात बैठकर, उपवेश्य अर्थात बिठाकर, शनैः शनैः तत्सरः प्राप्नोत्, यत्र मंथरकः निवसति तत्सरः प्राप्नोत् प्राप्तवान्। मंथरकः मित्रं वायसं दृष्ट्वा बहु प्रसन्नः अभवत्। मंथरकः मित्रं वायसं दृष्टवान् बहुदिनेषु, सः तं दृष्ट्वा बहु प्रसन्नः अभवत्, बहु प्रसन्नताम् अनुभूतवान्। अवदच्च, वायसं दृष्ट्वा किम् अवदत्? स्वस्य सख्ये, सखा शब्द अस्ति प्रथमा विभक्ति, सखा सखायौ सखायः, सखा सखायौ सखायः। द्वितीया विभक्ति सखायम सखायौ सखीन, सखायम सखा सखायौ सखायः प्रथमा, सखायम सखायौ सखीन। क्या बनेगा द्वितीय बहुवचन में? सखीन। तृतीया विभक्ति अस्ति सख्या, किं भवति? सख्या सखीभ्यां सखीभिः। चतुर्थी अस्ति सख्ये सखीभ्यां सखीभ्यः। सखा सखायौ सखायः प्रथमा, वदन्तु एकवारं सर्वे। सखा सखायौ सखायः सखायं सखायौ सखीन् द्वितीया, सखायं सखायौ द्वितीया, सख्या सखीभ्यां सखीभिः तृतीया, सख्या सखीभ्यां तृतीया, सख्ये सखीभ्यां सखीभ्यः चतुर्थी। सख्ये चतुर्थी। तर्हि स्वस्य सख्ये का विभक्ति अस्ति? सख्ये चतुर्थी, चतुर्थी। स्वस्य सख्ये लघुपतनकाय मंगलं कामये। यदा अस्माकं गृहम् अतिथि आगच्छति तर्हि शुभ आशीर्वचनेन स्वागतं कुर्मः खलु। तर्हि यदा लघुपतनकः मित्रस्य मंथरकस्य गृहम् आगच्छति तर्हि मंथरकः कथं स्वागतं करोति? स्वस्य सख्ये लघुपतनकाय मंगलं कामये, अहं मंगलं कामये इति यदा सः स्वागतं कृतवान् तदा लघुपतनकः अपि प्रत्यभिवादनम् अकरोत्। सः अभिवादनं कृतवान् मंथरकः, तर्हि लघुपतनकः प्रति अभिवादनं प्रत्यभिवादनम् अकरोत्।
कृतवान्। हिरण्यकः सः किं करोति? हिरण्यकः अपि मंथराय अभिनन्दनवचनम् अवदत्। सः अपि अभिवादनं कृतवान्। मंथरकः हिरण्यकं प्रति किम् अवदत्? मंथरकः हिरण्यकं प्रति अवदत् सुहृदे आखवे स्वस्ति। हाँ, स्वस्ति इति पदस्य प्रयोगः भवति। नमः, स्वस्ति, स्वाहा, एतानि पदानि सन्ति। किं किं पदमस्ति? स्वस्ति नमः, नमः स्वाहा। गणेशाय नमः, श्रीकृष्णाय नमः, तुभ्यं नमः। नमः इति पठित्वा आगतवन्तः सुभाषितेषु। पुनः स्वस्ति। स्वस्ति इत्युक्ते कल्याणम, आशीर्वाद के लिए स्वस्ति शब्द का प्रयोग होता है। स्वस्ति वाचन के मंत्र भी होते हैं। तो स्वस्ति का जब प्रयोग होता है तरी जिसको स्वस्ति बोलते हैं, बालकम स्वस्ति न बालकाय स्वस्ति, सज्जनम स्वस्ति सज्जनाय स्वस्ति, सुहृदम स्वस्ति सुहृदे स्वस्ति, सुहृदे स्वस्ति, अतिथिम स्वस्ति अतिथये स्वस्ति, स्वस्ति, वटुम स्वस्ति वटवे वटवे स्वस्ति। हाँ, वटुम स्वस्ति अतिथिम स्वस्ति इति अशुद्धम, द्वितीया विभक्ति शुद्धा नास्ति, अशुद्धा। नमः स्वस्ति। इतोपि एकः शब्दः अस्ति स्वाहा। अग्नये स्वाहा। हाँ, अग्नि शब्द स्वाहा, अग्नये स्वाहा। सोम स्वाहा, सोमये स्वाहा। सोमायै स्वाहा, सोम सोमये, सोमवे होगा। सोमवे कौन से गुरुजी ने पढ़ाया था? सोम शब्द किमन्तः? सोमाय सोमाय। स्वाहा, हाँ, न सोम, सोमाय स्वाहा। इंद्र, इंद्राय स्वाहा। प्रजापति, प्रजापति प्रजापत्यै प्रजापतये स्वाहा। प्रजापतये स्वाहा। अग्नि, अग्नि स्वाहा। सूर्य, सूर्याय स्वाहा। चंद्र, चंद्राय रुद्र, रुद्राय स्वाहा। सुंदर। अस्तु, एकं शब्दं वदामि, इतोपि भवतां परीक्षणं भविष्यति। स्विष्टकृत्। स्विष्टकृत्, स्विष्टकृतये स्वाहा। कृतये स्विष्टकृते स्वाहा। कृते हाँ, हलन्त शब्द अस्ति। रमेश महोदय सम्यक् वदति। स्विष्टकृते, स्विष्टकृत्, स्विष्टकृते स्वाहा। एवं चतुर्थी विभक्ति भवति। स्वाहा प्रयोगे, नमः प्रयोगे, स्वस्ति प्रयोगे, चतुर्थी। तर्हि हिरण्यकः किं वदति? सुहृदे आखवे स्वस्ति इति हिरण्यकं प्रति यदा मंथरकः वदति, हिरण्यकः यदा अभिवादनं करोति मंथरकस्य, तर्हि मंथरकः किम् अवदत्? सुहृदे आखवे स्वस्ति। आखवे इति किं प्रातिपदिकम्? आखु। आखु उकारान्त, तस्य चतुर्थी विभक्ति आखवे। आखुभ्याम् आखुभ्यः। सुंदर। इति प्रत्यवदत्। ततः ते सर्वे परस्परं मिलित्वा कुशलक्षेमं पृष्ट्वा सरसः तीरे उपाविशन्। सरसः का विभक्ति अस्ति? सरसः
प्रातिपदिकं किम् अस्ति? सरसः। अत्र प्रातिपदिकं किम्? सरः सरस्। सरः, सरसि, सरांसि। सरः, सरसि, सरांसि। षष्ठी विभक्ति भवति सरसः। सरसः तीरे उपाविशन्। उपाविशन् इति किम् अस्ति? लङ् लकार। हाँ, लङ् लकार। लङ् लकार अस्ति। तर्हि कथं तस्य रूपाणि? उपाविशन्, उपाविशताम्, उपाविशत् उपाविशत्, उपाविशताम्, उपाविशताम् उपाविशन् उपाविशन्। क्रियापदमस्ति विश्। अविशत, अविशताम, अविशन। उससे पहले उप लग गया, उससे पहले उप उपसर्ग है, तो क्या बन गया? उप का अ और अविशन का अ मिलके क्या बन गया? उपाविशत् उपाविशत। क्या बन गया? उपाविशत् उपाविशत् उपाविशत। दाम उपाविशन्। अस्तु, एवं भवति। तौ नद्याः तीरे उपाविशन् पर्याप्तं वार्ताम् अकुर्वन्। अस्तु, पुनः एकवारं कथां वयं पठामः। प्रारम्भतः कथां कः पठति? अहं वदामि। हाँ, द्वितीया विभक्त्याः कथां पठतु। एकदा लघुपतनकः। तत्र न, द्वितीया विभक्त्याः कथा। द्वितीया विभक्ति। हाँ, कथायां द्वितीया प्रयोगाः। पृष्ठसंख्या 19+100। कः पठति? अहं पठामि। गीता महोदया पठतु। अग्रे कः पठति? अहं पठामि। गीता महोदया, अनन्तरम् अवनी महोदया। द्वितीयं परिच्छेदं, पृष्ठसंख्या 19+100। गीता, अवनी महोदया, अनन्तरं नाम वदामि अग्रे। पठतु। आम्, कथायां द्वितीया प्रयोगाः। मित्रसम्प्राप्तिः। दाक्षिणात्ये जनपदे काञ्ची नाम नगरी आसीत्। काञ्चीं नगरीं निकषा एकः न्याघ्रोततरुः आसीत्। लघुपतनकः नाम वायसः तं तरुम् अधितिष्ठति स्म। सः एकदा तरुनिकषा कञ्चन दुरात्मनं व्याधम् अपश्यत्। तं दृष्ट्वा सः अचिन्तयत्, दिक् एतं पापात्मानं यः प्राणिनः हन्ति। किञ्च किम् एतेन निन्दावचनेन। इदानीं वटवासिनः पक्षिणः बोधयामि, अन्यथा एषः व्याधः तान् ग्रहीष्यति। ततः सः सर्वान् वटवासिनः पक्षिणः अबोधयत्। भोः पक्षिणः दुर्मनसं व्याधं पश्यत। एषः हस्ते तण्डुलान् जालं च गृहीत्वा आगच्छति। जालं प्रसार्य तण्डुलान् विकीर्ष्यति। तण्डुलान् खादितुं मा गच्छत, अन्यथा सः भवतः सर्वान् जालेन बद्ध्वा नेष्यति।
सुन्दरं बहु उत्तमम् अग्रे पठतु अवनी महोदय आम् तावता व्याधः तत्र आगच्छत् तं प्रदेशं दृष्ट्वा सः अचिन्तयत् समीचीनं स्थानम् एतत् एषः न्यग्रोधः वृक्षः एतं तरुम् उभयतः जलम् अस्ति तरुम् उपरि दक्षिणः उड्डयन्ते ते कदाचित् जलं पातुं तरुम् अधिष्ठातुं वा अत्र आगमिष्यन्ति ताण्डुलान् दृष्ट्वा जाले पतिष्यन्ति अतः तरुम् अभितः जालं प्रसारयामि एवं विचिन्त्य सः जालं प्रसारितवान् ताण्डुलान् च विकीर्णवान् अनन्तरं तरुं समया शान्तः अतिष्ठत् ते पक्षिणः अपि लघुपतनकस्य वाचं स्मृत्वा तान् ताण्डुलान् न अस्पृशन् सुन्दरं बहु उत्तमम् अग्रे सीता महोदय ताण्डुलान् तण्डुलान् अत्रान्तरे लघुपतनकः नगरीम् उपरि कपोतसमूहम् अपश्यत् चित्रग्रीवं नाम कपोतराजः बहुभिः कपोतैः सह तं तरुप्रदेशम् आगच्छत् सर्वे कपोताः तरुं परितः तण्डुलान् अपश्यन् यद्यपि लघुपतनकः तान् पक्षिणः न्यवारयत् तथापि क्षुधं शमयितुं कपोताः तान् तण्डुलान् खादितुं तत्र अपतन् एवं च ते सर्वे जाले बद्धाः अभवन् सुन्दरं बहु उत्तमम् अग्रे पृष्ठ संख्या 47 अधिकं 100 147 अग्रे कः पठति कथायां तृतीया प्रयोगाः अहं पठामि हाँ पठतु उन्नति महोदय कथायां तृतीया प्रयोगाः मित्रसम्प्राप्तिः कपोतराजः चित्रग्रीवः अपि सर्वैः कपोतैः पक्षिभिः च सह जाले बद्धः अभवत् सः बुद्ध्या एकम् उपायं चिन्तितवान् सः सर्वान् कपोतान् अवदत् भोः कपोताः भीत्या विना अवधानेन मम वचनं शृण्वन्तु वयं सर्वे एलया युगपत् उड्डयनं कुर्मः मम सख्या हिरण्यकेन मूषिकेण सह मिलामः तेन मुक्तिं प्राप्स्यामः तैः पक्षिभिः साकं कपोतराजः जालेन सहितः उड्डयनम् अकरोत् सर्वे कपोताः चित्रग्रीवस्य युक्त्या व्याधस्य दृष्टेः दूरम् अगच्छन् लघुपतनकः वायसः अपि कुत्र एते गच्छन्ति इति मत्या तेषां पृष्ठतः अगच्छत् सुन्दरं बहु उत्तमम् अग्रिमं परिच्छेदं कः पठति अहं पठामि आचार्यजी श्री महोदय स्वागतम् चित्रग्रीवः कपोतराजः स्वनिर्दिष्टेन यथा सर्वैः पक्षिभिः सह मित्रस्य मूषिकस्य बिलं प्राप्तवान् हिरण्यकेन स्वनिर्दिष्टेन पथ यथा पथा सर्वैः पक्षिभिः सह मित्रस्य मूषिकस्य बिलं प्राप्तवान् हिरण्यकेन आखुना सह चित्रग्रीवस्य प्राचीना मैत्री आसीत् हिरण्यकः कपोतराजं सपरिवारं जालेन बद्धं दृष्ट्वा दुःखितेन मनसा सर्वं वृत्तान्तम् अपृच्छत्
ज्ञात्वा च दन्तैः जालम् अकृतन् सर्वम् अकृन्तत् अकृन्तत् सर्वं सर्वं कपोताः मुक्ताः अभवन् ततः प्रीत्या स्वम् आश्रयस्थानम् अगच्छन्। सुन्दरं बहु उत्तमम्। अग्रिमं परिच्छेदं कः पठति? अहं पठामि। हाँ, प्राप्तिः पठतु। लघुपतनकः मूषिकस्य सुवृत्त्या प्रसन्नः अभवत्। बुद्धिमत्ता आखुना हिरण्यकेन सह वायसः लघुपतनकः अपि मैत्रीं कर्तुम् ऐच्छत्। तदर्थं सः हिरण्यकस्य बिलद्वारम् आगत्य तम् अवदत्, भोः हिरण्यक, अहं त्वया सह मैत्रीं कर्तुम् इच्छामि। भवान् कृपया बहिः आगच्छतु। वायसस्य वचनं श्रुत्वा हिरण्यकः अवदत्, अहो वायस, त्वम् इतः गच्छ। त्वया वैरिणा सह मम मैत्रीं कथम्? लघुपतनकः अपृच्छत्, भो हिरण्यक, एतावता आवयोः दर्शनम् एव नास्ति, तर्हि कथम् अहं तव वैरी अभवम्? हिरण्यकः प्रत्यवदत्, वैरं द्विविधं भवति, सहस्थित्या जन्मना च। तत्र सहस्थित्या वैरं तु कदाचित् समाप्तं भवति, किन्तु जन्मना वैरं तु सर्वदा तिष्ठति। यथा नकुलानाम् अहिभिः, नखायुधानां शष्पभोजिभिः, जलस्य वह्निना, शूनां मार्जारैः, दैत्यानां देवैः, दरिद्राणां धनिकैः, सिंहानां हस्तिभिः, लुब्धकानां हरिणैः, मूर्खाणां विद्वद्भिः, कुलटानां पतिव्रताभिः, सताम् असद्भिः, गुणरहितानां च गुणभिः सह। एतत् सुन्दरं श्रुत्वा बहु उत्तमम्। अग्रे कः पठति? अग्रिमं परिच्छेदं कः पठति? आकृतिः पठति वा? श्वेता महोदय पठति। एतत् श्रुत्वा वायसः अवदत्, यदि त्वं बहिः आगत्य मैत्रीं कर्तुं न इच्छसि तर्हि बिलस्थः भूत्वा एव मया सह मैत्र्या प्रतिदिनं गोष्ठीं कुरु। अहम् अपि बहिः स्थित्वा मैत्रीं निर्वहामि। हिरण्यकः वायसस्य वचसा मैत्रीं कर्तुं सम्मतः अभवत्। तदनन्तरम् उभौ सुभाषितगोष्ठ्या सुखेन कालम् अनयताम्। शनैः शनैः उभयोः मैत्री वृद्धिं गता। पश्चात् हिरण्यकः वायसे विश्वस्तः बहिः आगत्य तेन सह एकत्र एव उपविश्य गोष्ठीं करोति स्म। सुन्दरं बहु उत्तमम्। अग्रे चतुर्थी विभक्त्याः पाठः, चतुर्थी विभक्त्याः कथा। कः पठति चतुर्थी विभक्त्याः कथाम्? आकृतिः पठति वा? अश्विनी महोदय। आम्। स्वागतम्। पृष्ठसङ्ख्या 75+100 पाठ्यबिन्दुः कथायां चतुर्थी प्रयोगाः। पाठस्य नाम मित्रसम्प्राप्तिः। एकदा लघुपतनकः वायसः हिरण्यकं मूषिकम् अवदत्, भोः मित्र, इदानीम् एषः प्रदेशः मह्यं न रोचते। अस्मिन् देशे अनावृष्ट्या भयङ्करं दुर्भिक्षम् अभवत्। बुभुक्षिताः जनाः पक्षिभ्यः बलिम् अपि न प्रयच्छन्ति। गोभ्यः अग्रासनं न यच्छन्ति। गृहस्थाः वटुभ्यः, सन्न्यासिभ्यः,
अतिथिभ्यः च भिक्षां न यच्छन्ति। निर्धनाः धनवद्भ्यः, कृषकाः च वणिक्भ्यः द्रुह्यन्ति। प्रजाः राज्ञे असूयन्ति। अत्र जीवनं बहु कष्टकरम् एव। अतः अहं जीवनवृत्तैः अन्यत्र गन्तुम् इच्छामि। अग्रे पर्याप्तं, बहु सुन्दर। अग्रिमं परिच्छेदं कः पठति? दीपावली महोदय। दक्षिणापथे एकस्मिन् सरसि मम सख्या मन्थरकः नाम कच्छपः वसति। मयि तस्य महती प्रीतिः अस्ति, अतः तत्र गमिष्यामि। हिरण्यकः अवदत्, भो मित्र, अहम् अपि तव सुहृदः दर्शनाय चलिष्यामि। प्राक्तनं दुःखं मह्यं न रोचते, स्वात्मने असूयामि। तत्र गत्वा भवते सर्वश्रावयिष्यामि। वायसः हिरण्यकं स्वस्य पृष्ठस्य उपरि उपवेश्य शनैः शनैः उड्ड्य ततः सरः प्राप्त। तत्सरः प्राप्नोत्। अस्तु, अग्रे कः पठति? नेट्वर्क् गतं प्रायः भवत्याः। रमेश महोदय, पूर्णं करोतु अग्रे। रमेश महोदय पठतु, पूर्णं करोतु, पर्याप्तम्। स्वस्य सख्ये लघुपतनकाव्ये पर्याप्तं। दीपावली महोदय। रमेश महोदय पठति अग्रे। वायसः हिरण्यकं स्वस्य पृष्ठस्य उपरि रमेश महोदय, भवान् पठतु। आम्। मन्थरकः मित्रं वायसं दृष्ट्वा बहु प्रसन्नः अभवत्। अवदत् च, स्वस्य सख्ये लघुपतनकाय मङ्गलं कामये। लघुपतनकः अपि प्रत्यभिवादनम् अकरोत्। हिरण्यकः अपि मन्थरकाय अभिनन्दनवचनम् अवदत्। मन्थरकः हिरण्यकं प्रति सुहृदे आखवे स्वस्ति इति प्रत्यवदत्। ततः ते सर्वे परस्परं मिलित्वा कुशलक्षेमं च पृष्ट्वा सरसः तीरे उपाविशन्। सुन्दरं, बहु उत्तमम्। एवं प्रकारेण चतुर्थी विभक्ति पर्यन्तम् एषा कथा सम्पन्ना। तर्हि एकवारं पुनः कथां पूर्णां पठित्वा भवन्तः अत्र किं किं पदं चतुर्थी विभक्त्याः अस्ति, किं किं पदं तृतीया विभक्त्याः आगतमस्ति, किं किं पदं द्वितीया विभक्त्याः, प्रथमा विभक्त्याः इति पश्यन्तु, तस्य अभ्यासं कुर्वन्तु। पूर्णा कथा अपि स्मरणे भवतु, विभक्तिः अपि स्मरणे भवतु इति प्रयत्नं कुर्वन्तु। कथां रटित्वा स्मरणं न कुर्वन्तु, किन्तु कथां कथयित्वा, कथा मनोरञ्जनाय भवति, कथनार्थं भवति, तर्हि अन्यं जनं श्रावयितुं प्रयत्नं कुर्वन्तु। एतामेव कथां परिवारे एकं मित्रं वा आत्मीयजनं वा एतां कथां श्रावयतु। यथा वयं कथां वदामः तथैव श्रावयतु, केवलं पठित्वा इति न, किन्तु प्रारंभं भवन्तः पठनेन कर्तुं शक्नुवन्ति। पहली बार आप पढ़ करके उनको सुनाइए,
फिर कोशिश कीजिए उनसे पूछिए और बाद में वापस आप सुनाइए। आप ऐसा भी कर सकते हैं, दक्षिणापथे एकस्मिन् सरसि मम सखा मंथरकः नाम कच्छपः वसति। अब ये वाक्य बोल के आप पूछ सकते हैं, दक्षिणापथे कः निवसति, अथवा किम नाम कच्छपः निवसति, अथवा दक्षिणापथे कस्मिन् मंथरकः नाम कच्छपः निवसति। तो जिनको आप कथा सुनाएंगे वो वहां से उत्तर देंगे आपको। जो आपने वाक्य बोला है उस वाक्य को पहले बोलिए, फिर प्रश्न पूछिए। मयि तस्य महती प्रीतिः अस्ति, मयि कस्य महती प्रीतिः अस्ति, मयि तस्य कीदृशी प्रीतिः अस्ति, कस्मिन् तस्य महती प्रीतिः अस्ति। तो प्रश्न पूछेंगे तो आपको प्रश्न पूछने का भी वो अभ्यास होगा और उत्तरम वक्तुम अपि अभ्यासः भविष्यति। तो आपकी सुविधा के लिए ये कथा का पीडीएफ बना करके मैं आपको भेज दूंगा। द्वितीया से लेकर प्रथमा विभक्ति का जो कथा है वहां से लेकर के अंतिम तक कथा का पीडीएफ आपको मिल जाएगा। एवं अभ्यासं कुर्मः, अग्रे वयं पंचमीं विभक्तिं पठिष्यामः। एकवारं कथां पूर्णां कुर्मः, अनन्तरं पाठमपि वयं पठामः। पाठं पठित्वा सुभाषितानि च पठित्वा अग्रे वयं पंचमीं विभक्तिं प्रविशामः। तर्हि आगमनात् पूर्वं पंचमी विभक्त्याः पाठं वयं पठामः। गिरेः नदी प्रवहति, तर्हि पंचमी विभक्त्याः प्रयोगः भवति प्रवहति। दूरे भवति, वृक्षः अस्ति, वृक्षः अस्ति, फलम् अस्ति, वृक्ष फलं पतति, वृक्षात् फलं पतति। हस्तः अस्ति, लेखनी अस्ति, हस्तात् लेखनी पतति, हस्तात् लेखनी पतति। कोशः अस्ति, धनम् अस्ति, कोशात् धनं पतति। पतति, निर्गच्छति, निष्कासयामि, स्वीकरोमि। आगच्छामि, आगच्छति, पठामि। एतेषां क्रियापदानां यदा प्रयोगः भवति तदा पंचमी विभक्तिः भवति। तर्हि एवं प्रकारेण एतेषां पंचमी विभक्ति वाक्यानाम् एकदा पठनं कृत्वा वयम् आगच्छामः। वृक्षः वृक्षात्, वृक्षात् फलं पतति, तरुः, वृक्षः तरुः, तरोः फलं पतति, तरोः फलं पतति। रविः सूर्यः, सूर्यः सूर्यात् प्रकाशः आगच्छति, सूर्यात् प्रकाशः आगच्छति। रविः रवेः प्रकाशः आगच्छति। इन्दुः इन्दोः प्रकाशः आगच्छति। एवं प्रकारेण पञ्चम्याः वयं वाक्यानि पठित्वा आगच्छामः। अग्रे वर्गे अभ्यासं करिष्यामः। अधुना अत्रैव वयं वर्गं स्थगयामः। प्रश्नः अस्ति वा, कस्यापि जिज्ञासा वा, प्रश्नः? महोदय अस्तु, शान्तिमन्त्रं वदामः। ॐ सर्वे भवन्तु सुखिनः, ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। सभी को सादर नमो नमः। नमो नमः। स्वागतम् धन्यवादः। स्वागतम्, नमो नमः। धन्यवादः महोदय। स्वागतम्, नमो नमः। अस्ति वा प्रश्नः कस्यापि? महोदय हाँ, वदतु। एकक्षणम्
एक क्षणं रुकिए।